माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सुदर्शनाय नमः वासुदेवाय नमः पद्मनाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षाय नमः नारसिंहाय नमः अच्युताय नमः शरभ्यनाय नमः विपिन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठान्तबोधयिताजः एते भूमिकारकः एतेषां धर्मेण ब्रह्मकर्मस्मारभे ओम भूः ओम भुवः ओम स्वः ओम महः ओम धनः ओम गवः ओम सत्यम् ओम दस्य विग्रहरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम अम्बो ज्योतिर्सामदं ब्रह्मभर्गवस्वरम् महाभागा दुर्दक्षिणो द्वारा श्री परमेश्वरस्य श्री परमेश्वरके सत्तं शुभे शोभने मुहूर्ते श्री महाशंभोरत्नाय అందరూ చెప్పనా శ్రీ మహా శంభో రత్నాయ ప్రవర్తన మానస్య ఆధ్య బ్రహ్మణః ద్వితీయ పదార్థే శ్వేత వరాహ కల్పే వైవస్వత మన్వంతరే कलियुगे प्रथम भागे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेवाः दक्षिणदिग्भागे श्रीशैलस्य ईशान्य प्रदेशे कृष्णाकावेर्यो मध्यप्रदेशे शिवालये शिव सन्निधौ श्री ललिता परब्रह्मेश्वरी समेत अमरलिंगेश्वर स्वामी देवता सन्निधौ श्री परब्रह्मेश्वरी देवता सन्निधौ श्री सरस्वती